ब्रह्मसूक्तम् ब्रह्मविज्ञानम् प्रथमम् पुरस्ताद्विषीमतः सुरुचवेन आवह समुद्रिया उपमा अस्य विष्टाः सतश्च योनिमसतश्च विवः पिता विराजा वृषभोरयीनाम् अन्तरिक्षम् विश्वरूप आविवेश तमक्केरभ्यर्चन्ति वत्सम् ब्रह्मसन्तम् ब्रह्मणा वर्धयन्तः ब्रह्मदेवानजनयत् ब्रह्म विश्वमिदम् जगत् ब्रह्मणः क्षत्रम् निर्मितम् ब्रह्म ब्राह्मण आत्मना अन्तरस्मिन्निमे लोकाः अन्तर्विश्वमिदम् जगत् ब्रह्मैव भूतानाम् ज्येष्ठम् तेन कोऽर्हति स्पर्धितम् ब्रह्मन् देवास्त्रयस्त्रिविंशत् ब्रह्मण्येन्द्रः प्रजापती ब्रह्मणः विश्वा भूतानि नावीवान्तः समाहिता चतस्रासा प्रचरन्तग्नयः इमन्नो यज्ञन्नयत प्रजानन् घृतम् विन्वन्नजरगुम् सुवीरम् ब्रह्म समिद्भवत्याहुतीना